श्री गुरुभ्यो नमः। हरिः ॐ। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। श्रीमहागणाधिपतये नमः। अस्य श्रीरुद्रस्य प्रश्नस्य अघोर ऋषिः अनुष्टुप् छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता। अग्निक्रतुजरमायामिष्टकायागुंसतरुद्रीये जपाभिषेके विनियोगः। नमः शम्भवे च। अग्निहोत्रात्मने अङ्गुष्ठाभ्याम् नमः। मयो भवे च। दर्शपूर्णमासात्मने तर्जनीभ्याम् नमः। नमः शङ्कराय च। चातुर्मास्यात्मने मध्यमाभ्याम् नमः। मयस्कराय च। निरूढपशुबन्धात्मने अनामिकाभ्याम् नमः। नमः शिवाय च। ज्योतिष्टोमात्मने कनिष्ठिकाभ्याम् नमः। शिवतराय च। सर्वकृत्वात्मने करतलकरपृष्ठाभ्याम् नमः। नमः शम्भवे च। अग्निहोत्रात्मने हृदयाय नमः। मयो भवे च। दर्शपूर्णमासात्मने शिरसे स्वाहा। नमः शङ्कराय च। चातुर्मास्यात्मने शिखायै वषट्। मयस्कराय च। निरूढपशुबन्धात्मने कवचाय हुम्। नमः शिवाय च। ज्योतिष्टोमात्मने नेत्रत्रयाय वौषट्। शिवतराय च। सर्वकृत्वात्मने हस्त्राय फट्। भूर्भुवस्सुवरोमिति दिग्बन्धः। ध्यानम्। आपाताळनभस्थलान्तभुवन ब्रह्माण्डमाविस्फुरत् ज्योतिष्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतमेकमीशमनिशम् रुद्रानुवाकाञ्जपन् ध्यायेदीक्षितसिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चेत् शिवम्। ब्रह्माण्डव्याप्तदेहाभसितहिमरुचा भासमाना भुजङ्गैः कण्ठे कालाः कपर्दाः कलितशशिकलाश्चण्डकोदण्डहस्ताः त्र्यक्षा रुद्राक्षमाला सुललितवपुषः शाम्भवामूर्तिभेदाः रुद्राश्री रुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तु सौख्यम्। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतो दैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। या तैषः शिवतमा शिवम् बभूवते धनुः। शिवा शरव्या यातभतया न रुद्रमृडया। या ते रुद्रशिवा धनुरघोरा पापकाशिनी। तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः। यामिषुम् गिरिशन्तहस्ते बिभर्ष्यस्तवे। शिवाङ्गिरित्रताम् कुरुमाहि पुंसीः पुरुषम् जगत्। शिवेन वचसा त्वा गिरिशाच्छावदामसि। यथा नः सर्वमिज्जगदयक्ष्मकुम् सुमना असत्। अध्यवोचदधिभक्ता प्रथमो दैव्याभिषक्। अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः। असंयस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। ये चेमागुम् रुद्रा अभितो दिक्षुः श्रिताः सहस्रशो वैशागुम् हेणयीमहे। असंयोभसर्पतिनीलग्रीभो विलोहितः। उतैनम् गोपा अदृशन्नदृशन्नुदहार्यः। उतैनम् विश्वा भूतानि सदृष्टो मृडयादिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। अधो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः। प्रमञ्चधन्वनस्त्वमुभयोरात्रियोर्जाम् याश्च देहस्त इषवः पराता भगवो वपा। अवदत्यधनुस्वं सहस्राक्षसतेषु धे निशील्य शय्यानां मुखा शिवो नः सुमना भव। विज्यन्धनः कपर्दिनो विशल्यो बाणवागुं हुता अनेशह्नस्येषव आभुरस्य निषङ्गधिः। या ते हेतिर्मीढुष्टमहस्ते बभूव ते धनुः तयास्मान् परिभुजा। नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्याम् तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अधो यैषुधिस्तभारे अस्मन्निधेहितम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे नान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथाविने क्षेत्राणां पतये नमो नमः सूतायाहञ्चाय वनानां पतये नमो नमो रोहिताय पतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्तुताय औषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः। नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिण इषुधिपते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो निजेरवे परिचरायारण्यानां पतये नमो नमः श्रुकामिभ्यो जिघागुं सद्भ्यो मुष्णतां पतये नमो नमो शिमभ्यो नक्तञ्जलभ्यः प्रकुन्तानां पतये नमो नम उष्णीषिणे गिरिजराय कुरुञ्चानां पतये नमो नमः इषुमभ्यो धन्वामिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजभ्यश्च वो नमो नमोऽस्यभ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो स्वपतिभ्यश्च वो नमः। नम आव्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्त्रिगुंहतेभ्यश्च वो नमो नमो वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्चेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निधानेभ्यश्च वो नमो नम इषकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यः शनिभ्यश्च वो नमो नमः स्वभ्यश्च पतिभ्यश्च वो नमः। नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिभिष्टाय च नमो मेधुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्ण्याय च वस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुद्धियाय च नमः श्रोभ्याय च प्रतिशल्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्रोत्याय च वधान्याय च नमो वन्याय च कक्ष्याय च नमः श्रमाय च प्रतिश्रमाय च नमः आशुषेणाय च सुरधाय च नमः शूराय चावभिन्नते च नमो भर्मिणे च वरोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृजाय च नमो धूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमस्तीक्ष्णेषवेदायुधे च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पच्छाय च नमः काट्याय च नीत्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च भट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्रियाय च तप्याय च नमो वात्याय च रेष्मियाय च नमो वास्तव्याय च वास्तुराय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अन्ध्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीक्षाय च कूर्याय च नमः भार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाद्याय च नमः शिष्प्याय च भेन्याय च नमः शिखत्याय च प्रवाह्याय च नमः हिरण्याय च प्रवत्स्याय च नमः क्रिगंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गुह्याय च नमः स्वल्प्याय च गेह्याय च नमः कात्याय च गह्वरेष्ठाय च नमो आर्तदय्याय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लभ्याय च नमः ऊर्व्याय च शून्याय च नमः पन्याय च पन्नसज्जाय च नमो मकरमाणाय चाभिघ्नते च नमः आक्षितते च प्रक्षितते च नमो वह्किरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विजह्नत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीभक्तेभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माहेर्मा रोमो येषां किञ्चनाममत या ते रुद्रशिवा तनोः शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नामृणजीवसे इमागुं रुद्राय तपसे कभर्जिने क्षयद्वीराय प्रभरामहे मतिम् यथा नः शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृणानो रुद्रोतनामयस्कृधि क्षयद्वीराय नमसा विधेमते यच्छञ्जयाश्च मनुरायये पिता तदस्यामतव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानमुक्षन्तमुतमानमुक्षितम् मानोधीः पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषु वीरिषः वीरान्मानो रुद्रभामिनोऽवधीर्हविष्मन्तो नमसा विधेमते। आरात्ते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्नमस्मे ते अस्तु। रक्षा च नो अधिजदेव ब्रूह्यथा च नः शर्म यच्छद्विबर्हाः। स्तुहि शृणम् गर्तसदम् युवानम् मृगन्न भीममुपहर्तुमुग्रम्। मृडाजरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः। परिणो रुद्रस्य हेतुर्वृणक्त्वपरिद्वेषस्य दुर्मतिरघायोः। अवस्थिरामघवध्यस्तनुष्वमीढ्वस्तोकायतनयाय मृडय। मीढुष्टमशिवतमशिवो नः सुमना भव। परमे वृक्ष आयुधम् निधाय कृत्तिम् वसान आजरपिनाकम् बिभ्रदागहि। विकिरितविलोहित नमस्ते अस्तु भगवः। यास्ते सहस्रगुम् हेतयोऽन्यमस्मन्निवपन्तु ताः। सहस्राणि सहस्रधा बाहुवस्तव हेतयः। तासामीशानो भगवः पराचीनामुखा कृधि। सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम्। तेषागुम् सहस्रयोजने वधन्वानि तन्मसि।